ध्याये सुवर्णवर्णाभां त्रिनेत्रां चारुहासिनीं सर्वलक्षणसम्पन्ना मर्देन्दुकृतशेखरां चतुर्भुजां शङ्खचक्रधरां बालां स्वरूपिणीम् उद्यत्त्रिशूलनिर्भिन्न महिषां सिंहवाहिनीं मुक्तादामलसत्कण्ठा मुनिभिः स्तुतिपाठके सिद्धे देवगणे युक्ता कुमारीभिश्च सेवितां सर्वकामप्रदां दुर्गां वरदां भक्तवत्सलां महिषग्नि महामाये चामुण्डे मुण्डमालिनी द्रव्यं देहि जयं देहि श्रियं देहि नमोस्तुते रूपं देहि जयं देहि भाग्यं मे देहि चण्डिके पुत्रं देहि धनं देहि सर्वकामांश्च देहि मे।